उत्तमन्येन वन्देऽहं संकर्णादुत्तमं कायेन वाचा चित्तेन प्रमादेन मया तदं अक्षयं कममे मन्ते पूरिपञ्च तदा ददा कायेन वाचा चित्तेन प्रमादेन मया तदं अक्षयं समवेदम्म संकीर्तिको अनालिको कायेन वाचा चित्तेन प्रमादेन मया तदं अक्षयं समवेदं च सुपरिपन्नो सर्वे सत्तानुमोदन्तु सर्वसम्पत्तिसिद्धिः इदं मे ज्ञातिनं होतु सुखिता होन्तु ज्ञातयो इदं मे ज्ञातिनौकबुद्धि सन्दिद्धियो सनिशकोशहंखगप्पो कुलेषु अननिचित्तो न समुत्तं समासरे किञ्चिदेन विन्यो परे भवदेयं सुखिनो वागेमिनो होन्तु सर्वे सत्ता भवन्तु सुखितत्ता ये शिवानभूतस्ति तसावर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 
रक्षस नो वार्यावदस्सविदमितो येदं सतिम् अदित्यय ब्रह्मवेदं विहारं निगमाहु विपिञ्चानुपकम्मशीलवान् दर्शनेन सम्पन्नो कामेषु विनयभेदं न विजातु तपसेयं पुनरेति येन सत्यवचेन सुस्थिते होतु सत्पदा येन सत्यवचेन सत्पदुःखं विनश्यतु येन सत्यवचेन सत्पभयं विनश्यतु यानि भूतानि समागतानि पुंहानि वायानि वान्तरिक्षे सप्रेव भूता सुमना भवन्तु अतोऽपि सप्तचतुरन्नुपासितं तस्माद् भूतानि समेत सप्ते